मामुपस्तं बहवो ध्यानतपसं भूतामद्भागवन्तं ये यथा मां प्रपद्यन्ते तांस्तथैव वदाम्यहं मम वर्तमानं वर्तन्ते मनुष्यः पार्थ सहस्रं काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इयमेव क्षिप्रमि मानुषे लोके सिद्धिर्भवति पापचं चातुर्वर्ण्यमनश्रेष्ठं गुणकर्मविभागचं तस्य कर्तारमभिन्नं विद्धे कर्तारमव्ययम् नमां कर्माणि विपन्ति नमे कर्म फलं सुयम् इत्थं योगी जानाति कर्म भेदः सर्वज्ञते एवं ज्ञाता कृतं कर्म पूर्वजपि मुमुक्षुभिः गुरु कर्मैव तस्मात् पूर्वे पूर्वतरं कृतं किं कर्मेति कवयो व्यत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभं कर्मणो यपि बोद्धव्यं च विकर्मणः अकर्मणस्य बोद्धव्यं गहना कर्मणो गतिः कर्मणे कर्मये पश्य द कर्मणे च कर्मय सर्वबुद्धिमान मनुष्येषु स्वयुक्तः कृष्णकर्मणि यस्य सर्वसर्वरम्भः कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणि तमाहु पंडितं बुधः यत्कर्मफलसंज्ञं नित्यतृप्तनिराश्रयः कर्मणि अभिप्रवृत्तोऽपि नैवेद्यं करोति सः निराश्रयचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म पूर्णात्माति निर्विषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समासिद्धावसिद्धौ च कृत्वापि निवर्त्यते गतसङ्गस्य मोहस्य ध्यानावस्थितचेतसं यज्ञायाचरतरकर्म समग्रं प्रविलीयते प्रमाणपरं ब्रह्मविद् ब्रह्मानुब्रह्मणाभूतं ब्रह्मैव तद्गन्तव्यं ब्रह्मकर्म समन्वितं देवेव परे यज्ञं योगिनः परिभाषते ब्रह्मज्ञानवपरे यज्ञं यज्ञमेव पुष्पमति श्रोत्राद्यन्यं संयमाग्नि सुजुमति शब्दाद्यन्यं इन्द्रियाग्नि सुजुमति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि च परि आत्मसंयम योगाग्नं जुह्वति ज्ञानदीपते द्रव्ययज्ञस्ततो यज्ञं योगयज्ञस्तथा परि स्वाध्यायज्ञानि यज्ञस्य यतः संसिद्धः अपाने जुह्वति प्राणे पानं तथा परे प्राणापान गतिरुद्ध्वा प्राणनपरायणः अपरे नियताहारः प्राणं प्राणे सुजुह्वति सर्वभूते यविदो यज्ञक्षपितकल्पसा यज्ञशिष्टगतभुजो यान्ति ब्रह्मसमापनं नायं लोकोऽस्ति यज्ञस्य कुतोऽन्यः पुरुषः एवं प्रभुतः यज्ञः वितता ब्रह्मणो मुखे कर्मजानमितितं सर्वं नियं ज्ञात्वा विमुक्षसे श्रेयोमेव ज्ञान यज्ञ परन्तप सर्व कर्माखिलं प्राप्य ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षति ते ज्ञानं ज्ञानं तत्त्वदर्शिनां यज्ञात्मन पुनर्मोहः मेरोऽभ्याससि पाण्डव येन भूतानि शेषेण दक्षसात्मन्यतो महि अपि चेदसि पापेभ्यः सर्वभ्यः पापकृतवान् सर्वज्ञानपदविनैव वृजिनं सत्यमिष्यसि यथेधासि सर्वलोके भस्मसात् कुरुते अर्जुन ज्ञातापि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमेव विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मविद्यते श्रद्धावान् लभते ज्ञानं तं प्रहसयतीन्द्रियं ज्ञानं लब्ध्वा परं शान्ति मचिरेण विगच्छति अभ्यासः सद्गानस्य सस्यात्मा विनिक्षति नायं लोकोऽस्ति न परो न सुखं सस्यात्मनः योगसन्न्यस्तकर्माणां ज्ञानसंशयेन संशयः आत्मवत्तमकर्माणि निबध्नन्ति धनञ्जयः तस्मात् ज्ञानसम्भूतं वितस्तं ज्ञानस्य प्राप्नुना चिन्तनं सस्यं योगेन मार्तिष्ठोतिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीता सोपनिषत्सु प्रविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अर्जुन उवाच सन्न्यासं कर्मणं कृष्ण पुनर्योगं च संससि यच्छ्रेयतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरः भवेत् तैस्तु कर्मसन्न्यासं कर्मयोगो विशिष्यते
यह से नित्य सन्यासी यो न दृष्टि न कांक्षति निर्द्वंद्व हि महाबाहो सुखम बद्धा प्रमुच्यते सांख्य योग प्रतिपादना प्रोदत्ते न पंडिता एक अप्या इष्टतः सम्ये उभय विद्यते परं यत् सांख्ये प्राप्ते स्थानं तद्योगेन गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तो परिणोगतः योगयुक्तो मुनिः ब्रह्म न चिदेनाधिगच्छति योगयुक्तो शुद्धात्मा विचित्तात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा पूर्णपि न लिप्यते नैव किंचित करोमीति युक्तो मन्यते ततो पश्चात् श्रेणुं श्वसन् नष्टं गच्छन् स्वपन् श्वसन् प्रणपान् विसर्जन् गिन्नन् नोन्विसन्नि विसन्नपि इन्द्रियार्थेषु वर्तन्ते तिदावयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रविमोक्षसं कायेन मनसा बुद्ध्या केवलेन क्रियेणपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा प्रशुद्धये युक्तः कर्मणं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले शक्तो निवर्तते सर्वकर्माणि मनसा सन्न्यसास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन् न कारयन् न कर्तुं न कर्माणि लोकस्य सृजति प्रभु न कर्मफल संयोग स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञाने न वृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञाने ज्ञानं येषां नाशितमात्मनं तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तद्भुतस्तदात्मानः तन्निष्ठा तत्परायणः गच्छन्त्य पुनरावृत्ति ज्ञानिभूतकर्मसां विद्या विनय संपन्ने ब्राह्मणे कविहस्तनि सुनि चैव स्वभाव्ये च पंडिताः समदर्शिनः इह यद्यतितः संगो येषां साम्यस्य ब्रह्मणः निर्दोषं समं ब्रह्म तस्मात् ब्राह्मणे देव स्थितः न प्रक्षेत्रे प्राप्ये न अग्रे प्राप्ये चाप्यं स्थिरबुद्धिः सम्पूर्णो ब्रह्मणि स्थितः बाह्य स्पर्श स्वसत्तात्मा विद्यात्मनि यः स ब्रह्मयोगियुक्तात्मा सुखमक्षयं विष्णुते यही संस्पर्शदा भोगा दुख योनिर्मते आद्यन्तमन्तर्भूते नाद्यशुरमतिर्भुतः शक्नोति अवियुसोः प्राप्तश्रेयोमोचना कामक्रोधभवं वेग संयुक्तः ससुखीतरः योगः सुखं रामः तथान्तः ज्योतिरेवयं स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति नमस्ते ब्रह्मनिर्वाणं विषयं क्षीणकर्मसः छिन्नद्वैतैकात्मानं सर्वभूतहितैरतः कामक्रोधविरतानां यदि नामितचेतसः अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनः निष्प्रसन्नचित्तबहिर्भावः चक्षुचेवान्तर्भुतो प्राणापानो समो कीर्तन नासाभ्यन्तरचारिणः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगते च भयक्रोधो ये सदा मुक्त एव सः भोक्तारमेव तपसा सर्वोत्तमहेश्वरं श्रुतं सर्वभूतानां ज्ञातो शान्तिमिच्छति ओम तत्सदिति श्रीमद्भगवद्गीता सूत्रस्य प्रविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। श्री भगवान् उवाच अनाशितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न वेदं न चाक्रियं यं सन्न्यासमिति प्राहुः योगतं विद्धि पाण्डव न हि सन्न्यस्तसङ्कल्पो योगी भवति कस्तदा आत्मोक्षोर्गुणयोगः कर्मकारणमुच्यते योगारूढस्य तस्यैव सः कारणमुच्यते यदा हि विद्यार्थेषु न कर्म स्वनुसज्जते सर्वसंकल्प सन्यासी योगारूढस्तमुच्यते उद्धरेदात्मनात्मानं नात्मानमवसरदयेत् आत्मेवैरात्मनो बन्धु रात्मेन भूलात्मनः बन्धुरात्मनस्तस्य येन प्रेमात्मनः जितः येनात्मनस्तु शत्रुते वर्तेतात्मैव शत्रुः जितात्मनः प्रसन्नस्य परमात्मा समर्जितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानविदात्मा कूटस्थो विचितेन्द्रियः युक्त इत्युच्यते योगी सम्भूतस्मकाञ्चनः शृण्वतायदासीन मध्यस्थे नैस्य बन्धुषु साधु च पापेषु समबुद्धिर्विशिष्यते योगी युजित सततं मात्मनं रहसि स्थितः एकाकी चित्तात्मा निराशीरपरिग्रहः
सुचोदेश प्रतिष्ठाप्य स्थिरमासनमात्मना नातो चित्तनाथ नीचम चेलाजनं कुसुमतः तत्रैकाग्रमनं कित्वा युक्तचित्तेन्द्रिये क्रिया उपविश्यासने वियुज्य योगमात्मं विशुद्धये सममुखाय शिरोग्रीवं धारणचलं स्थिरं संप्रेक्ष्य नासिकाग्रं स्वं दिशा नवलोकयन् प्रसन्नात्मं विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयमनं चित्तो युक्त आशीर्वादं परः युज्यते सर्वात्मानं योगी नियतमानसः शान्तनिर्वाण परमं मत संस्थामति गच्छति नातस्तस्य योगोस्ति नाचेनात्मनस्मतः न चापि स्वप्नसिद्धस्य जागृतो नैव चात्मनः युक्तः विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति मुख्यः यदा विनियतं चित्तं मात्मन्येवावतिष्ठते निष्क्रियः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपोनिवातस्तो नैगते स्वप्नस्मृतं योगिनो चित्तस्य युज्यतो योगमात्मनः यत्र परमति चित्तं निरुद्धं योगसेवया यत्र जीवात्मनात्मानं पश्यन्नान्तरितुष्यति सुखमात्मकं यद्यत् बुद्धिग्राह्यमतीन्द्रियं वेपि यत्र जीवायम् इष्टतश्चरति तत्त्वतः यत्लब्ध्वा परं लाभं मन्यते नादिमन्मतः यस्मिन् स्थितमुखेन गुरुणापि विचार्यते कं विद्यालोकसंयोगं वियोगयोगसंयुतं सर्वस्य नियुक्तव्यो योगनिर्वहणचेतसं संकल्पप्रवाहकामं त्यक्त्वा सर्वानुशेषतः मनस्येन्द्रियग्रामं विनियम्य समन्ततः शनै शनैरुपरमे बुद्ध्या धृतिगिरितयम् आत्मस्थो मनः किन्त्वं न किञ्चिदपि चिन्तयेत् यतो निस्सरति मनश्चञ्चलमस्ति ततस्ततो विहरन्तं दात्मनीव संवेद प्रशान्तमनसंह्येन योगिनं सुखमुत्तमम् उपेति शान्तरसं ब्रह्मभूतमगर्मसं युज्यदेव सदात्मानं योगी विगतकर्मसं सुखेन ब्रह्मसंस्पर्शं मध्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि च मयि ईक्षते योगयुक्तात्मा सर्वत्र सर्वदर्शनं यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितो यो मां भजते कर्ममास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमेन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमोत्तमः अर्जुन उवाच योऽयं योगेश्वरः प्रोक्तः साम्येन मधुसूदन एतस्याहं पश्यामि चञ्चलतां स्थितिं स्थिराम् चञ्चलमिमनः कृष्ण प्रमाति बलवद्दृढं तस्याहं विग्रहं मन्ये वायव्यसुदुष्करं श्रीभगवानुवाच आसस्य महाबाहो मनोदुर्निश्चलम् अभ्यासेन कुर्तेः वैराग्येन च क्रियते हंसतात्मनो भोगो दुष्प्रापितुमेव पश्यामि यततं सत्यवाक्यमुपागतम् अर्जुन उवाच आयते सर्वैव हेतु योगाचरितमानसम् आप्राप्य योगसंसिद्धिं कामवतीं कृष्णं गच्छति कच्छिन्नभयकृष्णं छिन्नां भ्रमिव नश्यति अपतिष्ठो महाबाहो विगुणो ब्राह्मणः प्रति एतन्मे सत्यं कृष्णं क्षेत्रमश्यसुतं वदने संसिद्धास्य क्षेत्रने कुमकृति श्री भगवान उवाच कामदेव नामोत्र विनाशतस्य विद्यते नहि कल्याणं कश्चित् दुर्गतिं प्राप्तुमिच्छति प्राप्य पुण्यकृतं लोकं कृषित्वा शाश्वती समां शुचिनां स्मृतं गेहे योगभ्रष्टो विचारते अथवा योगिनामेव कुले भवति मम एतत् दुर्लभतरं लोकजन्म यदि दृशम् तत्र तं बुद्धिसंयोगं लभते पूर्वमेकम् एतत् चतुर्थो भूयः संसिद्धो पूर्णन्तरं पुनरभ्यसते तेन हेदेवसोऽपि सः जिज्ञासूपयोगस्य शब्दब्रह्मादि वर्तते प्रयत्नादकमानस्तु योगी संस्कृतिकीर्तिसः अनेक जन्म संसिद्धः ततो याति परं गतिं तपस्विभ्यो योगी ज्ञानिभ्यो मधुर्दिकः कर्मभ्यस्ततिको योगी तस्मात् योगी भव अर्जुन योगिनामपि सर्वेषां मत्तेनान्तरात्मना श्रद्धावान् भजते यो मां समयुक्ततमो मतः ओम तत्सदिति श्रीमद्भगवद्गीता स्वप्नसु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। ओम श्री परमात्मने नमः।
अतः सप्तमोऽध्याय। श्री भगवान उवाच मया सर्वमना पात योगं जन्मदाश्रय असंसत् समग्रं मां यथा ज्ञानसिकर्षिणो ज्ञाननित्यं सविज्ञानं तो वक्ष्यामि शेषतः यद्यात्मा न भूयोने ज्ञातव्यमनुश्रीष्यते मनुष्याणां सहस्रेषु कश्चित् ददति सिद्धये यततामपि सिद्धानां कश्चित् मामेति तत्त्वतः भूमिना पुनरो वायु खमनो बुद्धिरेव च अहंकारति यन्मेन भिन्ना प्रकृतिरस्तदा अपरेण तस्पन्यां प्रकृतिमिति मे परा जीवभूता महाबाहु एकं धारिते जगत् एतद्योनीनि भूतानि सर्वं अहं किन्तस्य जगतः प्रभवप्रणयस्तथा मत्तः परतरं नान्यं किञ्चिदस्ति गणञ्चये मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहं सुखोऽध्यये प्रभास्मि ससुसूर्यो प्रणामः सर्वेभ्येषु शब्दभेदोरसत्रिषु पुण्योगन्धपृथिव्यां च तेजस्तास्मि युगागसु जीवनं सर्वभूतेषु तपस्तास्मि तपस्विषु विद्यमानं सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिमतमस्मि तेजस्तेजस्विनाहं पदपल्लकाञ्चनं कामराजविवर्जितं धर्माविर्भूतिषु कामोऽस्मि भरतर्षभः ये सर्वसात्विका भावा राजसातामसरचे मते विदितामिति न त्वं तेषु ते महि श्रीभिर्गुणमयि भावि रेभिः सर्वविवर्जन मोहितं नापि जानाति मामेभ्यः परमोऽद्वयं देवीः सर्वगुणमयि माया दुरतया मामेव प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माया प्रज्ञानम् आश्रमभावमास्ता चतुर्विधा भजन्ते मां जनाः सुखितरोचनं आर्तो जिज्ञासुरकाति ज्ञानी च वर्तन्ते ते संज्ञानमित्युक्तं एकभक्तिर्विशिष्यते प्रियो हि ज्ञानमुच्यते मां सत्यममस्मि उदारा सर्वे विदिं ज्ञानितां नैव आस्थिता सयुक्तात्मा मामेवानुतमः बहुनां जन्मनां मन्त्रे ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति समात्मा सुदुर्लभं कामस्तैर्ते ज्ञानं प्रपद्यन्ते विदेवतं तं तं नियममास्तायं प्रपद्यमेतस्तं यो यो याम्यं तनुं गतं श्रद्धया चित्तमिच्छति तस्य तस्य च वाक्सुरं कामे विगतान्ति श्रद्धया सदयुक्तः तस्य रागरतीयते लभते च तथा कामं मयवितामितं अन्तवत्तु फलं तेषां तद्वत्यल्पमेतसां देवं देवचरितान्ति मद्भक्तायान्ति मामभिः अव्यक्तं व्यक्तिमान् वर्णं मन्यते मामूर्धय परं भावमचरणं ममाएव उत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृता मूढः न विजानाति लोभमामजन्मं वेदां समतीतां वर्तमानानि च भविष्यानि च भूतानि मां वेद तपस्विनः इच्छते समुखेन ये संतों कथां पापं जनानां पुण्यकर्मणां ते तु न मुनिर्मुक्तं भजन्ते मां विवृता जरामरण मोक्षाय मां प्रसन्नन्ति ते ब्रह्मतरितो कृष्ण मध्यात्मका वचाकिनं साधिभूतादिदेवानां साधियज्ञं च विदुः प्रायणकालपि चर्मा देवदृप्तचेतसा देवदृप्तचेतसा ॐ तत्सदिति श्रीमद्भगवद्गीता सूत्रसु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः। ओम श्री परमात्मने नमः। अष्टमोऽध्यायः। अर्जुन उवाच किं तत्प्रभो किमध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूतं च किं प्रोक्तं मदिदेवं किमुच्यते अधियज्ञकं तोत्रं तेऽस्मिन् मधुसूदनं प्रयाणकाले च कथं ययस्यनिकर्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मं भूतभावप्रकरणं विषयकर्म अधिभूतं स्वरूपं पुरुषस्थादिदेवं अधियज्ञकं देहदेवतं अंतकाले च मामेव ईश्वरमुक्तात्मनेव यः प्रयातिस्तद्भावं याति नास्त्यर्थसंशयः यज्ञं वा ईश्वरभावं तदिदन्त्येतमेव तत्तमेवेति मूर्तेय सदा तद्भावः तस्मात् सर्वेषु कालेषु मामनुस्मरेयुः
मय्य पितमनोर बुद्धि मामे वेशस संशयम् अभ्यासयोक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थं चिन्तयन् कविपुराणमनुशासितार मनोरणीया समनुस्मरेत्य सर्वस्य दानं रमचिन्त्यरूपं मामेत्यवर्णं तमसः परस्तु प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भोरमध्ये प्राणमावेश्य गम्यं शतं परं पुरुषमुपेति यदा सर्वेदविदो वदन्ति विशन्यत्यं तयोर्विक्रामं यदि चतो ब्रह्मचर्यं चरन्ति तदेवं संग्रामः ब्रह्मस्य सर्वान् संयमे मनोहरति गुणति च मूर्धन्यः प्राणं मास्तितो योगदर्शनम् ओमित्येकाक्षरं ब्रह्म ज्ञानमानमनुस्मरणं यः प्रयाति तदेव शयाति परमगतिम् अन्ये चेता सततं यो मां विस्मृति स तस्याहं सुलभपात्रं नित्ययुक्तस्य मुक्तिनाम् मामोपेतपुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति मात्मानं संसिद्धि परमोन्नतम् अब्रह्मभुवना लोकं पुनरावृत्तिमोचनं मामोपेतपुत्रेय पुनर्जन्म जन्मस्य सहस्रलोके पर्यन्तं मर्यब्रह्मणं रात्रियुक्तस्य देहोरात्रविमोचनम् अव्यक्ताव्यक्तेश्वरः प्रपञ्चहरामि रात्र्यकवे प्रविशन्ति तत्रैवाव्यक्तसम्मुखं भूतग्रामस्य देवाय भूत्वा भूत्वा प्रलीयते रात्र्यकवे शरपार्थं प्रपञ्चहरामि परतस्मात् भावं व्यक्तो व्यक्तसनातनं यस्य सर्वेषु भूतेषु नश्यसु न विनश्यति अव्यक्तोऽक्षरमित्युक्तः तमाहु परमां गति यं सम्परिनिवर्तन्ते तद्धाम परमं मम पुरुषः स परमार्थः भक्त्या लभ्यस्मरणीयं यस्यान्ते सर्वभूतानि येन सर्वविदं ततं यत्र कालविलम्बितं मामतिं चेद्वैरोचिनां पर्याप्तायान्तिककालं वक्ष्यामि वरदर्शनः अग्निज्योतिर्शुक्लः शर्मासौकरं तत्र पर्याप्तं गच्छन्ति ब्रह्म विमोचनं धूमोरात्रिविष्णु शर्मासा दक्षिणायनं तत्र चान्द्रमसः ज्योति योगी प्राप्यति शुक्लकृष्णप्रतिहते जगतः शाश्वते मते एकैकाग्रते मन्या वर्तते पुनः नेतसति प्राप्तज्ञानं योगी मुक्ति प्रस्थानं तस्मात् सर्वेषु प्राप्तेषु योगो भवति वेदेषु यज्ञेषु तपस्सु चैव दानेषु यज्ञोऽन्यफलं प्रतिष्ठम् आद्येतिता सर्वमिदं विदित्वा योगी परं स्थानमुपेति च योगी परं स्थानमुपेति च ॐ तत्सदिति श्रीमद्भगवद्गीता सुप्रसिद्धं ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नामाष्टमोऽध्यायः ॐ श्री परमात्मने नमः अथ नवमोऽध्यायः श्री भगवानुवाच इदं तु ते प्रियतमं प्रवक्ष्याम्यतिशयते ज्ञानं विज्ञानसहितं यज्ञकर्मोक्षसे शुभं राजविद्याराजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमनं शोषदुःखं अश्रद्धानां धर्मशास्त्रं अप्राप्यमाने वर्तन्ते मृत्युसंसारव्रतमनि मया तत्विदं सर्वं जगद्व्यक्तमूर्तिनां मस्तानि सर्वभूतानि न चान्तेषु स्थितं न च मस्तानि भूतानि पश्यमे योगेश्वरं भूतभिन्नं च भूतस्वं ममात्मा भूतभावनं यथा आकाशतो नित्यं वायुः सर्वत्र भूतानि तथा सर्वाणि भूतानि मस्तानि तु भूतानि सर्वभूतानि भूतेय प्रकृतिं यान्ति मां कल्पक्षे पुनस्तानि कल्पान्तोषितानि प्रकृतिं स्वमोष्टभ्य विश्जामि पुनः भूतग्रामं कृष्णं मावशं प्रकृतिं न च मां कानि कर्माणि निबध्नन्ति धनञ्च उदासीनवदासीनं मशक्ते सुकर्मसु मयि देशं प्रकृतिः श्रुतिसचराचरं हेतूनां न कौन्तेय जगति परिवर्तते अवचान्ति मां मूढा मानुषं तदवासुरं परं भावमजन्तं मम भूतमेश्वरं मोहासमुपकर्माणो
गोविज्ञानविचेतसं राक्षसीमसुनिचैव प्रकृतिमोहिनीं चितां महात्मानस्तमं पार्थं देवीं प्रकृतिमाश्रितां भजते देवी मनसो ज्ञात्वा भूतादिमं सततं कीर्तयन्तो मां यदन्तस्य दृढमुतं नमस्यन्तस्य मां भक्त्या नित्ययुक्तस्य मुक्तादिशते ज्ञानेन जाप्यते यजन्तो मामुपासते एतद्वदप्रतिज्ञानं बहुधा विश्रुतो मुखम् अहं कथनं यज्ञ स्वतमं सदं मन्त्रमय निर्वाच्य मामव्यतिरक्तं पितामहस्य जगतो मितं माता धाता पितामहः वेदे भूतोंकार रक्षामि तुर्यवचः पति भर्ता प्रभु साक्षी निवास शरणं श्री प्रभव प्रलय स्थानं निदानं बीजमभयम् तपमेव वर्षं दीर्घविशिखामि च अमृतं च विद्युस्य शतसचारम् अर्जुन त्रिविक्रमां सोमपपूतपामा यज्ञे हिंस्वा सर्वति प्रार्थयन्ति ते पुण्यमासं यस्मैन्द्रलोकं मश्नन्ति दिव्यां दिवि देवभूम् एतां भूत्वा स्वर्गलोकं विस्मृत्य क्षिणे भूत्य भाग्यलोकं विशन्ति एवं प्रहीता मनो ब्रह्म गतागतं कामकामकामजनम् अरण्यासिद्धयुक्तो मां ये जना परिपासते तेषां नित्यविरूपाणां योगक्षेमाः ये भवता भक्ता यजन्ते सर्वं तेऽपि भाग्यवन्ते यजन्ते विधिपूर्वकम् अहमि सर्वयुक्तानां भोक्ता च प्रभुरेव न त्वमभिजानन्ति तस्य नातस्य यान्ति देवतान्यवान् पितृयान्ति पितृयान् भूतानि यान्ति भूते च यान्ति मध्याजन्मः पत्रं पुष्पं फलं तोयं यो मे भक्त्या परिचयं तदहं भक्तिवर्णकं मश्नामि परितां यत् करोषि दशनासि यत् होषि ददासि यत् तपस्सि कौन्तेय तत् कुरुष्व मदर्पणम् शुभाशुभफलैरेव मोक्षस्य कर्मफलबले सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपेक्षसि समं सर्वभूतेषु नमैत्य स्वस्ति प्रिय ये भजन्ति त्वां भक्त्या मयि तेषु चाप्यः अपच सुदुराचारं भजतमान्यभाग सादरं समन्तव्यं सदनष्टोयिस्ता क्षिप्रं भवति धर्मात्मान् शस्त्रशान्ति निगच्छति कौन्तेय प्रतिचरति नमे भक्ता प्रणश्यति मां निपातो वास्नित्य ये विशुपापयोस्य स्त्रियो वेश्य तथा सुत्रास् ये पियान्ति पराप्रति ये पुनर्वामनं पुण्यं भक्ताराजसीस्तथा अनित्यमसुखं लोके विप्राप्य भजस्तमा मन्मुना भवभक्तो पद्यातिमानमसुरो मामे वेश्यसि रूपेण मात्मानमपरात्म ओम तस्सदिति श्रीमद्भगवद्गीता स्वप्नसु प्रविद्याय योगशास्त्रे श्रीकृष्णानुसंवादे राजविद्याराजगुह्य योगो नमोऽध्यायः ओम श्री परमात्मने नमः अथ दशमोऽध्यायः श्री भगवानुवाच भूय एव महाभावं शृणुमय परमं वचनं यत्तेह प्रेमाणाय वक्ष्यामि तथापि नमे विदोषोगणा प्रभवनवरसेय हेमाग्निदीपानं न्यासिनं च सर्वसं योगं च मनाति च वेत्ति लोकमैश्वरम् आसगुणसंवर्त्यसु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमः सत्यं तमस्समः सुखं दुःखं भवं भावं भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं विस्मृति च भवन्ति भावभूतानां मध्य एव पृथक्पिता वात्सल्य सत्यपूर्णे चत्वारो मनवस्पदा मद्भावा मानसा जाता येषां लोके प्रजाः एतां विभूतियोगं च मम व्यतिकल्पता स्वामिकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभुः मत्तः सर्वप्रवर्तते इति मत्वा भजन्ते मां भूताभावसमन्वितः मच्चिता मन्त्रं प्राणान् बोधयन्ते परस्परं कथयन्ते सुखं नित्यं तुष्यन्ति च रमन्ति च तेषां सकलयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धिपूर्वकं तं येन माम् उपयान्ति तेषां मां ज्ञानजं तमां नास्याज्ञानभावस्तु
ज्ञान दीपेन अर्जुन वाचन परम ब्रह्म परम धाम पवित्र परम भवन पुरुषं शाश्वतं दिव्यं मादिदेव च विभु अहमस्तात्र शिरस्सर्वे देवस्य नारदं स्तुतं अशितो देवरूप्यस्य स्वयं च प्रभुस्य सर्वमेतद् पुण्यं यन्मामपि सिकेशव नैते भगवन् विदुर्देवानः स्वयं पुनरात्मानं वेद्यत्वं पुरुषोत्तमं भूतभावनुभूतेश देवदेव च गणपति वक्तुर्नश्यशेषेण दिव्यया विभूतया व्याभिविभूति लोका निमस्तिरपि तिष्ठसि कथं विद्यामहं योगी त्वां सदा परिचित्य केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया